क्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मम कां पाण्डवाश्चैव इमकुर्वत सञ्जय उवाच दुष्टान्तु पाण्डवानीकं यूर्यं दुर्योधनस्तदा आचार्य उपसंगम्य राजवाचनमब्रवीत् पश्येत्यं पाण्डुपुत्रान् आचार्य महतीं च यूर्यं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वास धीमार्जुन समायुधि युयुधानो विराटस्य द्रुपदस्य महारथः अस्माकं दुष्टकेतुसकीर्तान काशीराजस्य वीर्यवान् पुरुजित् कुञ्जिभोजस्य शैवस्य नरपुङ्गवः युधामनुष्य विक्रान्त युद्धमौजस्य वीर्यवान् सौभद्रो द्रौपदेर्यास सर्वैव महारथः अस्माकं तु विशिष्टाये तानि भोजे विजोत्तम नायका मम सैन्यस्य संज्ञात्रं ब्रवीत्।